ओम श्री गणेशाय नमः। ओम श्री वेदपुरुषाय नमः। श्री मातृपितृचरणकमलेभ्यो नमः। हरिः ओम आशुः शिशानो वृषभो न भीमो घना घनः शोभणस्सरिखणीनां संक्रन्दनो निमिष एकवीरः शतगुंशेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुश्चवने न धृष्णुना तदिन्द्रेण जयत तत्सहध्वं जुधो नर इकुहस्तेन वृष्णा शैखुहस्तैः शनिखङ्गिभिर्वशेषगुं सृष्टा सायुध इन्द्रो गणेन सगुं शिष्टजित्सोमपा बाहुषजुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पति परिदीयारथे नरच्छोहा मित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमीणो जुधा जयन्नश्मा कमेद्यविदारधानां बलविज्ञायस्तवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिषत्वाशहो जाजेत्रमिन्द्ररथमातिष्ठ गोत्रविदं गोविदं वज्रवाहुञ्जयन्तमज्म प्रमीणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुषगुं रबध्वम् अविगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रतनाखाडध्योष्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतुषो महादेवसेना नाम विभञ्जतेन जयन्तेन मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्याना मरुता गुं शर्द उग्रह्म महामनशाम्भुवनच्यवानां गोखुदेवाना जयता मुदस्थात उद्यरेखायामघवन्ना युधान्युषत्वना मामकाना मनागुंषि उद्वुत्रहन्वाजिनां वाजिनान्युत्रधानां जयतां जन्तुघोखाः अस्माकमिन्द्रः समृद्धे खुध्वजे सुष्माकञ्जा इकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवे अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्ये परेः अभिप्रेः निर्दहर्षु शोकैरन्धेना मित्रास्तमसा सचन्ताम् अवसृष्टा परापतसरभ्ये ब्रह्मशगुंसिते गच्छामित्रान् प्रपद्यस्व मामी खाङ्कञ्चनोच्छिकः प्रीता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु वाहवो न धृष्या यथा शत अशौजासेना मरुतः परेखामभ्यै तिन ओजसा स्पर्धमाना ताङ्गुहत तमसा पव्रते न जथामि अन्यो अन्यन्न जान्नन यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते वर्मणा चादयामि सोमस्त्वा राजा वृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मद हरिः ओम बिभ्राट् बृहत्पिपदु सौम्यं
मध्वायुर्दध्यपदावप्रिहुतम् वातजूतोजो अभिरक्ष्यतित्मना प्रजाः पुपोखपुरुधा विराजति उदुत्यञ्जातवेदशं देवं वहन्ति केतवः दृश्ये विश्वाय सूर्यम् येन पावकचक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्यावध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वा जज्ञगुं समञ्जाते तं प्रज्ञधायं वै नश्चित्रं देवानां तं प्रज्ञधा पूर्वथा विश्वधेमथा ज्येष्ठता तिम्बर्हि गदगुं स्वर्विदम् प्रतीचीनं वृजनन्दुहसि धुनिमा शुञ्जयन्तमनुया सुवर्धसे अयं वै नश्चोदयत्प्रश्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य विप्रामतिभिर्हन्ति चित्रं देवानामुदगादनी कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्य सुखस्य आनैडाभिर्वितते सुशस्ते विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिविद्वे मनीखा यदद्यकच्च वृत्तहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वस्तरणिर्विश्वदरि सतो ज्योतिष्कृतसि सूर्य विश्वमाभाषिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तुर्वितदगुं सञ्जभार यदेदयुक्तः हरितः सदस्थाद्राद्रात्रिवासस्सनुते शिमस्मै तन्मित्रस्य वरुणस्यापि चक्षे सूर्यो रूपं कृणुते द्योरूपस्थे अनन्तमन्यदृष्टदस्य पायः कृष्णमन्यधरितः सम्भरन्ते बडमहा असि सूर्यवडादित्यमहा असि महस्ते सतो महिमा पनश्यते धा देवमहा असि वट्सूर्यस्रवसा महा असि सत्रादेवमहा असि मह्नादेवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्याम् श्रायन्त इव सूर्यं विश्वेन्द्रिन्द्रक्षभक्ष वशो निजाते जनमान ओजसा प्रतिभा गन्धदि दिमा अद्या देवा उदिता सूर्यस्य निरगुंहषः विप्रेता निरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्येन सविता रथेन देवो जातिभुवनानि पश्यन् हरिः ॐ भूं भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवतोदैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनुरघोरा पापकाशिनी तया नस्सन्वासन्तमया गिरिशन्ताभिचाकशेः जामिखं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरिततां कुर्मा हिगुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिशाचा वदामषि यथा नः सर्वमि जगदक्ष्मगुं सुमना अशत अद्य ऊचदधिवक्ता प्रथमो देव्योऽभिषक अहिष सर्वाञ्जं भयन् सर्वाश्च धातुधान्यो धराचिः पराशुव असौजस्ताम्रो अरुणौत बभ्रुः सुमङ्गलः जय चैनगुं रुद्रा अपितो दिक्षु श्रुताः सहस्रसो वैखा गुंहेड इमहे अशोजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नुदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथोजे अश्वशत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनुसमुभयोरात्योर्जाम् जास्तते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत
अनिशन्नस्य इखव आभुरस्य निखङ्गदेः जातेः तिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतसमक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् विणक्तु अखोद इकुदिस्तवारे अस्मन्निदेहि तम्मा अवतत धनुष्टकुं सहस्राक्षसदे खुदे निषेधशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय कृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्वकं मानो क्षन्तमुतमान उक्षितं मानो वदेः पितरं मोतमातरं मानः प्रियासन्नो रुद्ररीरिकः मानस्तो केतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिकः मानो वीरान्युद्रभामिनो वधीरः विस्मन्तः शतमित्वा हवामहे नमो हिरण्यबाहवे शैनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्वकीमथे पथेनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमः हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखदे गुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतेः प्रदिशः सन्तुमयम् ॐ विष्णोरराटमसि विष्णोः स्नप्तेस्थो विष्णोः शूरसि विष्णो ध्रुवोषि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवश्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रथमनाय नमः सर्वभूतदमनाय मनोनमनाय नमः अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो ॐ शिवो नाम शिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंषेः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्न आसुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ॐ सर्वे खां वायेखवेदानां गुङ्रसो यत्सां सर्वे खामेवेनमेतद्वेदानां गुङ्रसेनाभिषिञ्चते ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः हरिः ॐ आशुः शिशानो वृषभो न भीमो घना घनः शोभणस्य रेखणीनां संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुश्चवने न धृष्णुना तदिन्द्रेण जयत तत्सहध्वं जुधो नर इकुहस्तेन वृष्णा शैखुहस्तैः शनिखङ्गिभिर्वशेषगुं सृष्टा सायुध इन्द्रो गणेन सगुं शिष्टजित्सोमपा बाहुषद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पति परिदीयारथे नरच्छोहा मित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमीणो जुधा जयन्नश्मा कमेद्यविदारधानां बलविज्ञायस्तवीरः
प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिषत्वाशहो जाजेत्रमिन्द्ररथमातिष्ठ गोत्रविदं गोविदं वज्रवाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो अनुषगुंरबध्वम् अविगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुष्टवनः प्रतनाखाड्योष्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतुषो महादेवसेना नाम विभञ्जतेन जयन्तेन मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्याना मरुता गुं शर्द उग्रह्म महामनशाम्भुवनच्यवानां गोखुदेवाना जयता मुदस्थात उद्यरेखायामघवन्ना युधान्युषत्वना मामकाना मनागुंषि उद्भुत्रहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृद्धे खुध्वजे सुष्माकञ्जा इकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवे अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्ये परेः अभिप्रेः निर्दहरसुशोकैरन्धेना मित्रास्तमसा सचन्ताम् अवसृष्टा परापदसरभ्ये ब्रह्मशगुंसिते गच्छा मित्रान् प्रपद्यस्व मामीखाङ्कञ्चनोच्छिकः प्रीता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु आहवो न दृश्या यथा शत अशौजासेना मरुतः परेखामभ्यै तिन ओजसा स्पर्धमाना ताङ्गुहत तमसा पव्रते न जथामि अन्यो अन्यन्न जान्नन यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते वर्मणा चादयामि सोमस्त्वा राजा वृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मद हरिः ॐ बिभ्राट् बृहत्पिपदु सौम्यं मध्वायुर्दध्यपदावबृहुतं वातजोतोजो अभिरक्षतित्मना प्रजाः पुपोखपुरुधा विराजति उदुत्यञ्जातवेदशं देवं वहन्ति केतवः दृश्ये विश्वाय सूर्यम् येन पावकचक्षसा भुरण्यन्तं जना अनु त्वं वरुण पश्यसि देव्यावध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वा यज्ञगुं समञ्जाते तं प्रज्ञधायं वै नश्चित्रं देवानां तं प्रज्ञधा पूर्वथा विश्वधेमधा ज्येष्ठतात्यम्बर्हि खदगुं स्वर्विदम् प्रतीचीनं वृजनन्दोहसि धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वै नश्चोदयत्प्रश्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य विप्रामतिभिर्हन्ति चित्रं देवानामुदगादनी कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्य सुखस्य
आनैडाभिर्विदते सुशस्ते विश्वा नरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिविद्वे मनीखा यदद्य कच्च वृत्तहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वस्तरणिर्विश्वदरि सतो ज्योतिष्कृतसि सूर्य विश्वमाभाषिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तुर्वितदगुं संजभार यदिदयुक्तः हरितः सदस्थाद्राद्रात्रिवासस्सनुते शिमस्मै तन्मित्रस्य वरुणस्य विचक्षे सूर्यो रूपं कृणुते द्योरूपस्थे अनन्तमन्यदृष्टदस्य पायः कृष्णमन्यधरितः संभरन्ते बडमहा असि सूर्यवडादित्यमहा असि महस्ते सतो महिमा पनश्यते धा देवमहा असि वट्सूर्यस्रवसा महा असि सत्रादेव महा असि मह्नादेवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्याम् श्रायन्त इव सूर्यं विश्वेन्द्रिन्द्रक्षभक्ष वशो निजाते जनमान ओजसा प्रतिभा गन्धदि दिमा अद्या देवा उदिता सूर्यस्य निरगुंहषः विप्रेता निरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्येन सविता रथेन देवो जातिभुवनानि पश्यन् हरिः ॐ भूं भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवहुतोदैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनुरघोरा पापकाशिनी तया नः सन्वासन्तमया गिरिशन्ताभिचाकषेः जामिकं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरिततां कुर्मा इगुंषेः पुरुषं जगत शिवेन वचसा त्वा गिरिशाचा वदामषे यथा नः सर्वमि जगदक्ष्मगुं सुमना अशत अद्य ऊचदधिवक्ता प्रथमो देव्योऽभिषक अहिष सर्वाञ्जं भयन् सर्वाश्च धातुधान्यो धराचीः पराशुव असौ जस्ताम्रो अरुणौत बभ्रुः सुमङ्गलः जय चैनगुं रुद्रा अपितो दिक्षु श्रुताः सहस्रसो वैखा गुंहेड ईमहे अशोजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथोजे अश्वशत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनुसमुभयो रात्योर्जां जास्तते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनिशन्नस्य इखव आभुरस्य निखङ्गदिः जातेः तिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतसमक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् विणक्तु अखोद इकुदिस्तवारे अस्मन् हितं मा अवतत धनुष्टगुं सहस्राक्षसदे खुदे निषेधशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नाथताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्वगं मानो क्षन्तमुतमान उक्षितं मानो वदेः पितरं मोतमातरं मानः प्रियासन्नो रुद्ररीरिकः मानस्तो केतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिकः मानो वीरान्युद्रभामिनो वधीरः विस्मन्तः शतमित्वा हवामहे नमो हिरण्यबाहवे शैनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्वकीमथे पथेनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमः हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखदे गुवयो दिव्यन्तरिक्षे पयोधाः पयस्वतेः प्रदिशः सन्तु मजम्
ॐ विष्णोरराटमसि विष्णोः स्नप्तेस्तु विष्णोः शूरसि विष्णो ध्रुवोषि वैष्णवमसि विष्णुवित्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवश्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रथमनाय नमः सर्वभूतदमनाय मनोन्मनाय नमः अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवों ॐ शिवो नाम शिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंषिः निवर्तयाम्यायुखेनाद्याय प्रजननाय राय स्पोखाय सुप्रजास्वाय सुवीर्याय ॐ विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्न आसुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि ॐ सर्वे खां वायिखवेदानां गुङ्ग्रसो यत्सां सर्वे खामेवेनमेतद्वेदानां गुङ्ग्रसेनाभिषिञ्चते ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः हरिः ॐ आशुः शिशानो वृषभो न भीमो घना घनः शोभणस्सरिखणीनां सङ्क्रन्दनो निमिष एकवीरः शतगुंशेना अजयत्साकमिन्द्रः सङ्क्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुश्चवने न धृष्णुना तदिन्द्रेण जयत तत्सहध्वं जुधो नर इकुहस्तेन वृष्णा शैखुहस्तैः शनिखङ्गिभिर्वशेषगुं सृष्टा सायुध इन्द्रो गणेन सगुं शिष्टजित्सोमपा बाहुषदुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पति परिदीयारथेन रक्षोहा मित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमीणो जुधा जयन्नश्मा कमेद्यविदारधानां बलविज्ञायस्तवीरः प्रवीरः सहस्वान्वाजीषहमान उग्रः अभिवीरो अभिषत्वाशहो जाजेत्रमिन्द्ररथमातिष्ठगो गोत्रविदं गोविदं वज्रवाहुञ्जयन्तमज्मप्रमीणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुषगुं रबध्वम् अविगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रतनाखाढ्योष्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतुषो महादेवसेना नाम विभञ्जतेन जयन्तेन मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्याना मरुता गुं शर्द उग्रह्म महामनसां भुवनच्यवानां घोखो देवाना जयता मुदस्थात उद्यरेखायामघवन्ना युधान्युषत्वना मामकाना मना गुंषि उद्वुत्रहन्
वाजिनां वाजिनान्युद्रधानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृद्धे खुध्वजे सुष्माकं जायिकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवे अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्ये परेः अभिप्रेः निर्दहर्षु शोकैरन्धेना मित्रास्तमसा सचन्ताम् अवसृष्टा परापदसरभ्ये ब्रह्मशगुंसिते गच्छा मित्रान् प्रपद्यस्व मामी खाङ्कञ्चनोच्छिकः प्रीता जयता नर इन्द्रो वः शर्म गच्छतु उग्रावः सन्तु आहवो न दृश्या यथा शत अशौजासेना मरुतः परेखामभ्यै तिन ओजसा स्पर्धमाना ताङ्गुहत तमसा पव्रते न जथामि अन्यो अन्यन्न जान्नन यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाः शर्म गच्छतु मर्माणि ते वर्मणा चादयामि सोमस्त्वा राजा वृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मद हरिः ॐ बिभ्राट् बृहत्पिपदु सौम्यं मध्वायुर्दध्यपदावबृहुतं वातजोतोजो अभिरक्ष्यतित्मना प्रजाः पुपोखपुरुधा विराजति उदुत्यञ्जातवेदशं देवं वहन्ति केतवः दृश्ये विश्वाय सूर्यम् येन पावकचक्षसा भुरण्यन्तं जना अनु त्वं वरुण पश्यसि देव्यावद्धर्जु आगतगुं रथेन सूर्यत्वचा मध्वा जज्ञगुं समञ्जाते तं प्रज्ञधायं वै नश्चित्रं देवानां तं प्रज्ञधा पूर्वथा विश्वधेमथा ज्येष्ठता त्यम्बर्हि खदगुं स्वर्विदम् प्रतीचीनं वृजनन्दोहसि धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वै नश्चोदयत्प्रश्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य सुन्न विप्रामदिभिर्हन्ति चित्रं देवानामुदगादनी कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्य सुखस्य आनैडाभिर्विदते सुषस्ते विश्वा नरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिविद्वे मनीखा यदिद्यगच्छ वृत्तहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वस्तरणिर्विश्वदरि सतो ज्योतिष्कृतसि सूर्य विश्वमाभाषिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्वितदगुं सञ्जभार यदिदयुक्तः हरितः सदस्थाद्राद्रात्रिवासस्सनुते शिमस्मै तन्मित्रस्य वरुणस्य विचक्षे सूर्यो रूपं कृणुते द्योरूपस्थे अनन्तमन्यदृष्टदस्य पायः कृष्णमन्यधरितः सम्भरन्ते वडमहा असि सूर्यवडादित्यमहा असि महस्ते सतो महिमा पनश्यते धा देवमहा असि वट्सूर्यस्रवसा महा असि सत्रादेवमहा असि मह्नादेवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्याम् श्रायन्त इव सूर्यं विश्वेन्द्रिन्द्रक्षभक्ष वशो निजाते जनमान ओजसा प्रतिभा गन्धदि दिमा अद्या देवा उदिता सूर्यस्य निरगुंहषः
विप्रेता निरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्येन सविता रथेन देवो जातिभुवनानि पश्यन् हरिः ॐ भूं भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवतो दैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनुरघोरा पापकासिनी तया नस्सन्वासन्तमया गिरिशन्ताभिचाकषेः जामिकं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरिततां कुर्मा हिगुंषेः पुरुखं जगत शिवेन वचसा त्वा गिरिशाचा वदामषि यथा नः सर्वमि जगदक्ष्मगुं सुमना अशत अद्य ऊचदधिवक्ता प्रथमो देव्योऽभिषक अहिष सर्वाञ्जं भयन् सर्वाश्च धातु धान्यो धराचिः पराशुव असौ जस्ताम्रो अरुणौत बभ्रुः सुमङ्गलः जय चैनगुं रुद्रा अपि तो दिक्षु श्रुताः सहस्रसो वैखा गुंहेड इमहे अशोजो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नुदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथोजे अश्वशत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनुसमुभयो रात्योर्जाम जास्तते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनिशन्नस्य इखव आभुरस्य निखङ्गदिः जातेः तिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतसमक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् विणक्तु अखोद इकुदिस्तवारे अस्मन्निदेहि तम्मा अवतत धनुष्टगुं सहस्राक्षसदे खुदे निषेधशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्वगं मानो क्षन्तमुतमान उक्षितं मानो वदेः पितरं मोतमातरं मानः प्रियासन्नो रुद्ररीरिकः मानस्तो केतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिकः मानो वीरान्युद्रभामिनो वधीरः विस्मन्तः शतमित्वा हवामहे नमो हिरण्यबाहवे शैनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्वकीमथे पथेनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमः हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखदे गुवयो दिव्यन्तरिक्षे पयोधाः पयस्वतेः प्रदिशः सन्तुमजम् ॐ विष्णोरराटमसि विष्णोः स्नप्तेस्थो विष्णोः शूरसि विष्णो ध्रुवोषि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवश्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रथमनाय नमः सर्वभूतदमनाय मनोनमनाय नमः अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवोम् ॐ शिवो नाम शिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंषेः निवर्तयाम्यायुखेनाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्न आसुव
ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरुखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ॐ सर्वे खां वायिख वेदानां गुङ्रसो यत्सां सर्वे खामेवेन्मेतद्वेदानां गुङ्रसेनाभिषिञ्चते ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः हरिः ॐ आशुः शिशानो वृषभो न भीमो घना घनः शोभणस्सरिखणीनां सङ्क्रन्दनो निमिष एकवीरः शतगुंशेना अजयत्साकमिन्द्रः सङ्क्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुश्चवने न धृष्णुना तदिन्द्रेण जयत तत्सहध्वं जुधो नर इकुहस्तेन वृष्णा शैखुहस्तैः शनिखङ्गिभिर्वशेषगुं सृष्टा सायुध इन्द्रो गणेन सगुं शिष्टजित्सोमपा बाहुषदुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पति परिदीयारथेन रक्षोहा मित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमीणो जुधा जयन्नस्मा कमेद्यविदारधानां बलविज्ञायस्तवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिषत्वाशहो जाजेत्रमिन्द्ररथमातिष्ठ गोत्रविदं गोविदं वज्रवाहुञ्जयन्तमज्म प्रमीणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुषगुं रबध्वम् अविगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रतनाखाड्योष्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतुषो महादेवसेना नाम विभञ्जतेन जयन्तेन मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्याना मरुता गुं शर्द उग्रह्म महामनशाम्भुवनच्यवानां गोखुदेवाना जयता मुदस्थात उद्यरेखायामघवन्नायुधान्युषत्वना मामकाना मना गुंषि उद्वुत्रहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तुघोखाः अस्माकमिन्द्रः समृद्धे खुध्वजे सुष्माकञ्जा इकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेव अवताहवे अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्ये परेः अभिप्रेः निर्दहर्षु शोकैरन्धेना मित्रास्तमसा सचन्ताम् अवसृष्टा परापतसरभ्ये ब्रह्मशगुंसिते गच्छामित्रान् प्रपद्यस्व मामी खाङ्कञ्चनोच्छिकः प्रीता जयता नर इन्द्रो वः शर्म गच्छतु उग्रावः सन्तु आहवो न धृष्या यथा शत अशौजासेना मरुतः परेखामभ्यै तिन ओजसा स्पर्धमाना ताङ्गुहत तमसा पव्रते न जथामि अन्यो अन्यन्न जान्नन यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाः शर्म गच्छतु
मर्माणि ते वर्मणा छादयामि सोमस्त्वा राजा वृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मद हरिः ॐ बिभ्राट् बृहत्पिपदु सौम्यं मध्वायुर्दध्यपदावबृहुतं वातजूतोजो अभिरक्ष्यतित्मना प्रजाः पुपोखपुरुधा विराजति उदुत्यञ्जातवेदशं देवं वहन्ति केतवः दृश्ये विश्वाय सूर्यम् येन पावकचक्षसा भुरण्यन्तं जना अनु त्वं वरुण पश्यसि देव्यावध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वा जज्ञगुं समञ्जाते तं प्रज्ञधायं वै नश्चित्रं देवानां तं प्रज्ञधा पूर्वथा विश्वधेमथा ज्येष्ठतातिं बर्हि गदगुं स्वर्विदं प्रतीचीनं वृजनन्दोहसि धुनिमा सुञ्जयन्तमनुयासु वर्धसे अयं वै नश्चोदयत्प्रश्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य सुन्न विप्रामतिभिर्हन्ति चित्रं देवानामुदगादनी कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्य सुखस्य आनैडाभिर्वितते सुषस्ते विश्वा नरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिविद्वे मनीखा यदद्यगच्छ वृत्तहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वस्तरणिर्विश्वदरिसतो ज्योतिष्कृतसि सूर्य विश्वमाभाषिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तुर्वितदगुं सञ्जभार यदिदयुक्तहरितः सदस्थाद्राद्रात्रिवासस्सनुते शिमस्मै तन्मित्रस्य वरुणस्यापि चक्षे सूर्यो रूपं कृणुते द्योरूपस्थे अनन्तमन्यदृष्टदस्य पायः कृष्णमन्यधरितः संभरन्ति बडमहा असि सूर्यवडादित्यमहा असि महस्ते सतो महिमा पनश्यते धा देवमहा असि भट्सूर्यस्रवसा महा असि सत्रादेवमहा असि मह्नादेवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्याम् श्रायन्त इव सूर्यं विश्वेन्द्रिन्द्रक्षभक्ष वशो निजाते जनमान ओजसा प्रतिभा गन्धदि धीमा अद्या देवा उदिता सूर्यस्य निरगुंहषः विप्रेता निरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्येन सविता रथेन देवो जातिभुवनानि पश्यन् हरिः ॐ भूं भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवतो दैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनुरघोरा पापकाशिनी तया नस्सन्वासन्तमया गिरिशन्ताभिचाकषेः जामिकं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरिततां कुर्मा इगुंषेः पुरुखं जगत शिवेन वचसा त्वा गिरिशाचा वदामषि यथा नः सर्वमि जगदक्ष्मगुं सुमना अशत अद्य ऊचदधिवक्ता प्रथमो देव्योऽभिषक अहिश्च सर्वाञ्जं भयन् सर्वाश्च धातु धान्यो धराचिः पराशुव असौ जस्ताम्रो अरुणौत बभ्रुः सुमङ्गलः जय चैनगुं रुद्रा अपितो दिक्षु श्रुताः सहस्रसो वैखा गुंहेड ईमहे अशोजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नुदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथोजे अश्वशत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनुसमुभयो राज्ञोर्जाम् जास्तते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो
विसल्यो बाणवा उत अनिशन्नस्य या इखव आभुरस्य निखङ्गदिः जातेः तिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतसमक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् विणक्तु अकोद इकुदिस्तवारे अस्मन्निदेहि तम्मा अवतत धनुष्टकुं सहस्राक्षसदे खुदे निषेधशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय विष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्वकं मानो क्षन्तमुतमान उक्षितं मानो वदेहि पितरं मोतमातरं मानः प्रियासन्नो रुद्ररीरिकः मानस्तो केतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिकः मानो वीरान्युद्रभामिनो वधीरः विस्मन्तः शतमित्वा हवामहे नमो हिरण्यबाहवे शैनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्वकीमथे पथेनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमः हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखदे गुवयो दिव्यन्तरिक्षे पयोधाः पयश्वतेः प्रदिशः शन्तुमयम् ॐ विष्णोरराटमसि विष्णोः स्नप्तेस्थो विष्णोः शूरसि विष्णो ध्रुवोषि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवश्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रथमनाय नमः सर्वभूतदमनाय मनोनमनाय नमः अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवोम् ॐ शिवो नाम शिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंषेः निवर्तयाम्यायुखेनाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्न आसुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि ॐ सर्वे खामवायिखवेदानां गुंरसो यत्सां सर्वे खामेवेनमेतद्वेदानां गुंरसेनाभिषिञ्चते ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः।